पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। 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 पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं
रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। पलाशपुष्पसङ्काशं ताराकाग्रहमस्तकं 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 रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्।
पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् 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 पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम्
रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। पलाशपुष्पसङ्काशं ताराकाग्रहमस्तकम् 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 रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्।
पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् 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 पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रौद्रात्मकं घोरं तं
केतुं प्रणमाम्यहम्। पलाशपुष्पसङ्काशम् ताराकाग्रहमस्तकम् रौद्रं रौद्रात्मकं घोरम् तं केतुं प्रणमाम्यहम्। पलाशपुष्पसङ्काशम् ताराकाग्रहमस्तकम् रौद्रं रौद्रात्मकं घोरं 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 तं केतुं प्रणमाम्यहम्। पलाशपुष्पसङ्काशम् ताराकाग्रहमस्तकम्
रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् पलाशपुष्पसङ्काशं ताराकाग्रहमस्तकम् रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् पलाशपुष्पसङ्काशं ताराकाग्रहमस्तकम् रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् पलाशपुष्पसङ्काशं ताराकाग्रहमस्तकम् रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् पलाशपुष्पसङ्काशं ताराकाग्रहमस्तकम् रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् पलाशपुष्पसङ्काशं ताराकाग्रहमस्तकम् रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् पलाशपुष्पसङ्काशं ताराकाग्रहमस्तकम् रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् पलाशपुष्पसङ्काशं ताराकाग्रहमस्तकम् रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् पलाशपुष्पसङ्काशं ताराकाग्रहमस्तकम् रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् पलाशपुष्पसङ्काशं ताराकाग्रहमस्तकम् रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् पलाशपुष्पसङ्काशं ताराकाग्रहमस्तकम् रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् पलाशपुष्पसङ्काशं ताराकाग्रहमस्तकम् रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् पलाशपुष्पसङ्काशं ताराकाग्रहमस्तकम् रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् पलाशपुष्पसङ्काशं ताराकाग्रहमस्तकम् रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् पलाशपुष्पसङ्काशं ताराकाग्रहमस्तकम् रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् पलाशपुष्पसङ्काशं ताराकाग्रहमस्तकम् रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् पलाशपुष्पसङ्काशं ताराकाग्रहमस्तकम् रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्
पलाशपुष्पसङ्काशम् ताराकाग्रहमस्तकम् रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। पलाशपुष्पसङ्काशम् ताराकाग्रहमस्तकम् रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। पलाशपुष्पसङ्काशम् ताराकाग्रहमस्तकम् रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। पलाशपुष्पसङ्काशम् ताराकाग्रहमस्तकम् रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्।